देवैः कृता अन्तर्माया स्तुतिः। देवावूचुः श्रीशक्तिः पावनी तान्तु पुष्टिं परमनिष्कलां वयं स्तुमो महाभक्त्या महादव्यक्तरूपिणीं शिवां शिवकरीं शुद्धां स्थूलां सूक्ष्मां परावराम् अन्तर्विद्यामविद्याख्यां प्रीतिमेकाग्रयोगनीं त्वं मेधा त्वं धृतिस्त्वं ह्रीस्त्वमेका सर्वगोचरा त्वं दीदितः सूर्यगता सुप्रपञ्चप्रकाशिनी या तु ब्रह्माण्डसंस्थानं जगद्वीशेषु या जगत् आप्यायति ब्रह्मादींस्तां मन्तान् या त्वामपगा य एकः सर्वजगतां प्राणभूतः सदा गतिः देवानां च य आधारः स न भवां स्वांस्तवांशकः एवं विसारि यत्तेजः सर्वत्रैव समीद्यते तत्ते रूपं जगद्बीजं बहुधा यच्च दृश्यते या ब्रह्मलोकपाताल सान्तारालगता सदा सा त्वं वियन्मद्य बहिर्ब्रह्माण्डस्य च सर्वतः अचलाचलचक्रेण यन्त्रिता या प्रपूचसुः जगद्धात्री लोकमाता सा च त्वं माधवी चितिः त्वं बुद्धिस्त्वं त्वदिशया त्वं माता छन्दसां गतिः गायत्रीं त्वं वेदमाता त्वं सावित्री सरस्वती त्वं माता सर्वजगतां त्वं त्रयी कामरूपिणी त्वं हि निद्रास्वरूपेण प्राणिनो निर्जरादयः ये स्वर्गादोकसः सर्वान् सुखयन्ती प्रमोहसि त्वं लक्ष्मीः पुण्यकर्त्रीणां पापिनां त्वं हि यातना तथा नीतिभृतां श्रीश्च सुखदानेशिकी धृतिः त्वं शान्तिः सर्वजगतां त्वं कान्तिश्चन्द्रगोचरा त्वं धात्री सर्वभूतानां लक्ष्मीस्त्वं विष्णुमोहिनी त्वं तत्त्वरूपा भूतानां पञ्चानामपि सारकृत् त्वं त्रिलोकी महामाया त्वं नीतिर्मोहकारिणी संसारचक्रेश्वराशोय सर्वभूतं महेश्वरः भ्रामयन्नस्ति च यथा सा त्वं मया महेश्वरी जयन्ती जययुक्तानां ह्रीविद्यानीतिरुत्तमा गीतिस्त्वं सामवेदस्य ग्रन्थिस्त्वं यजुषां हुतिः समस्तगीर्वाणगणस्य शक्तिस्तमोमयी सत्त्वगुणैकदृश्या रजः प्रपञ्चानुभवैककारिणी यानुस्तुता भव्यकरीह सास्तु संसारसागरकरालतरङ्गदुःखनिस्तारकरितारिणीश्चितिरीतिहीना याष्टाङ्गरूपपरपावनकेलिगीत विक्षेपकारिणी गिरौ प्रणमां तां वै नासाक्षिवक्त्रभुजवक्षसि मानसे च धृत्वा सुखानि विददाति सदैव जन्तोः निद्रेति याति सुभगा जगती भवानां सा नः प्रसीदतु धृतिस्मृतिवृत्तिरूपा सृष्टिस्थित्यन्तरूपाय सृष्टिस्थित्यन्तकारिणी सृष्टिस्थित्यन्तशक्तिर्या सा माया नः प्रसीदतु इति कालिकापुराणे चतुर्विंशाध्यायान्तर्गता देवैः कृता अन्तर्माया स्तुतिः समाप्ता।